श्रीलक्ष्मीनारायणस्तोत्रम् श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमणगोविन्दा भक्तकामप्रपूरका नारायणनमस्तुभ्यं त्राहि मां भवसागरात् दामो सर्वापत्ति दामोदरमहोदार सर्वापत्तिनिवारणा ऋषिकेशनमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धरश्रीवत्सलाञ्छना मेघश्यामनमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जानेदा न धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयाम् त्राहि मां भवसागरात् नमः समो यद्यपि पापकर्ता न तस्समोथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण काम प्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् सर्वा निवारणा। सर्वापत्तिनिवारणा नमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरुदयां त्राहि मां भवसागरात् न मस्समो यद्यपि पापकर्ता न त्वसमोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्दा भक्तकामप्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदरमहोदारे सर्वापत्तिनिवारणा ऋषिकेशनमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो त्वं केवलं कुरु दयाम् त्राहि मां भवसागरात् नमः समो यद्यपि पापकर्ता न तस्समोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्थं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण काम प्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् सर्वा निवारणा सर्वापत्तिनिवारणा नमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरुदयां त्राहि मां भवसागरात् न यद्यपि पापकर्ता न त्वसमोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीहरि भक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्दा भक्तकामप्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदरमहोदार सर्वापत्तिनिवारणा ऋषिकेशनमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छना मेघश्यामनमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयाम् त्राहि मां भवसागरात् नमः समो यद्यपि पापकर्ता न तस्समोथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण काम प्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् सर्वा निवारणा सर्वापत्तिनिवारणा नमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु कुरुदयां त्राहि मां भवसागरात् न मम यद्यपि पापकर्ता न त्वसमोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्दा भक्तकामप्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् महोदारे सर्वापत्ति निवारणा ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धरश्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो त्वं केवलं कुरु दयाम् त्राहि मां भवसागरात् नमः समो यद्यपि पापकर्ता न तत्समोऽथापि हि पापहर्ता विज्ञापितं ते तदशेषसाक्षीन् मामुद्धरार्थं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण काम प्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् निवारणा ऋषिकेश नमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरु कुरुदयां त्राहि मां भवसागरात् न मस्समो यद्यपि पापकर्ता न त्वत्समोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण भक्तकामप्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदरमहोदार सर्वापत्तिनिवारणा ऋषिकेशनमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठ निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छना मेघश्यामनमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो त्राहि मां भवसागरात् न जानेदा न धर्मादि योगं यागं तपोजपं त्वं केवलं कुरु दयाम् त्राहि मां भवसागरात् नमः समो यद्यपि पापकर्ता न तस्समोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्थं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण भक्त प्रपूरका भक्तकामप्रपूरका नमस्तुभ्यं त्राहि मां भवसागरात् सर्वा निवारणा सर्वापत्तिनिवारणा नमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदा पद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस् त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो जपं त्वं केवलं कुरुदयां त्राहि मां भवसागरात् न मम यद्यपि पापकर्ता न त्वसमोऽथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्तं पतितं तवाग्रे श्रीनिवासजगन्नाथ श्रीहरिभक्तवत्सला लक्ष्मीपते नमस्तुभ्यं त्राहि मां भवसागरात् राधारमण गोविन्दा भक्तकामप्रपूरका नारायण नमस्तुभ्यं त्राहि मां भवसागरात् दामोदरमहोदार सर्वापत्तिनिवारणा ऋषिकेशनमस्तुभ्यं त्राहि मां भवसागरात् गरुड्वज वैकुण्ठा निवासिन् केशवाच्युता जनार्दन नमस्तुभ्यं त्राहि मां भवसागरात् शङ्खचक्रगदापद्म धर श्रीवत्सलाञ्छना मेघश्याम नमस्तुभ्यं त्राहि मां भवसागरात् त्वं माता त्वं पिता बन्धुः सद्गुरुस्त्वं दयानिधिः त्वत्तोऽन्यो न परो देवस्त्राहि मां भवसागरात् न जाने दानधर्मादि योगं यागं तपो त्वं केवलं कुरु दयाम् हि मां भवसागरात् नमः समो यद्यपि पापकर्ता न त्वत्समोथापि हि पापहर्ता विज्ञापितं त्वे तदशेषसाक्षीन् मामुद्धरार्थं पतितं तवाग्रे श्रीलक्ष्मीनारायणस्तोत्रं श्रीलक्ष्मीनारायणार्पणमस्तु ॐ नारायणाय नमः ॐ श्रीलक्ष्मीनारायणाय नमः